मैं सत्यनारायण मिश्र, संस्कृत आचार्य, सरस्वती शिशु मंदिर, स्टेशन रोड, बाढ़। भैया बहन, आज मैं देववाणी संस्कृतम कक्षा पंचमी एकादशः पाठः स्वामी विवेकानंदः विषय बिंदु के साथ उपस्थित हूँ। सर्वप्रथमं पाठस्य वाचन कार्यम आरंभ करता हूँ। आप सभी पुस्तक पर देखें और ध्यानपूर्वक सुने। स्वामी विवेकानंदः एकः महापुरुषः, तस्य चरितं सर्वदा स्मरणीयं भवति। विवेकानन्दस्य जन्म कलकत्ता नगरे अभवत्। तस्य पिता विश्वनाथ दत्तः, तस्य माता च भुवनेश्वरी देवी। तस्य प्रथमं नाम नरेन्द्रः इति आसीत्। नरेन्द्रः बाल्यात् एव क्रीडापटुः, दयालुः, विचारशीलः च आसीत्। ईश्वरस्य अस्तित्वविषये तस्य शंका आसीत्। शास्त्राणाम् अध्ययनेन अपि तस्य शंकापरिहारः न जातः। बहूनां पंडितानां साधूनां च सकाशात् अपि शंकापरिहारः न अभवत्। अन्ते श्रीरामकृष्ण परमहंसस्य सकाशात् तस्य सन्देहपरिहारः अभवत्। श्रीरामकृष्णस्य दिव्यप्रभावेन नरेन्द्रः आकृष्टः अभवत्। सन्यासम् अङ्गीकृत्य तस्य शिष्यः अभवत्। सर्वत्र श्रीरामकृष्णस्य उपदेशानां प्रचारं कर्तुं प्रस्थितवान्। सः विश्वधर्मसम्मेलने भागं ग्रहीतुम् अमेरिकादेशस्य शिकागो नगरं गतवान्। तत्र विविधदेशीयान् जनान् उद्दिश्य हिन्दूधर्मविषये भाषणं कृतवान्। तेन सः विश्वप्रसिद्धः अभवत्। तदनन्तरं सः देशविदेशेषु भारतीयदर्शनस्य, हिन्दूधर्मस्य च प्रचारं कृतवान्। केचन विदेशीयाः अपि तस्य शिष्याः अभवन्। भारते अन्यत्र च रामकृष्णमठान् संस्थापितवान्। एते मठाः अधुना अपि भारतीयदर्शनस्य प्रचारकार्यं निर्वहन्ति। विवेकानन्दस्य वाणी चैतन्यदायिनी आसीत्। सः भारतीयान् उत्तिष्ठत्, जाग्रत्, दीनदेवो भव, दरिद्रदेवो भव इति संबोधितवान्। तस्य उपदेशाः अमूल्याः। विवेकानन्दः जीवनस्य 39तमे अल्पे एव वयसि समाधिं गतवान्। धन्यः सः महापुरुषः। अब हम लोग इस पाठ में आए हुए कठिन शब्दार्थ के बारे में जानेंगे। शब्दार्थाः। तस्य अर्थात उसका, चरितम चरित्र, अभवत हुआ, बाल्यात् बचपन से, क्रीडापटुः खेल में चतुर, अध्ययनेन अध्ययन से, शंका परिहारः शंका का समाधान, जातः हुआ, बहुनाम बहुतों का, अन्ते अंत में, सकाशात
संपर्क से, दिव्य प्रभावेण दिव्य प्रभाव से, आकृष्टः आकर्षित, अंगीकृत्य धारण करके, सर्वत्र सभी जगह, प्रस्थितवान प्रस्थान किए, कर्तुम करने के लिए, भागम हिस्सा, तत्र वहाँ, ग्रहीतुम लेने के लिए, जनान लोगों को, न नहीं, च और, उद्देश्य उद्देश्य से, कृतवान किए, केचन कई, अधुना अपि आज भी, एव ही, तेन उससे, एते ये सब, वयसी आयु में, 39वें 39वें वर्ष में, धन्य धन्य। इसके पश्चात आइए हम सभी इस पाठ में वाक्य का हिंदी भाषा अनुवाद जानते हैं। एकादशः पाठः स्वामी विवेकानंदः। 11वां पाठ स्वामी विवेकानंद। स्वामी विवेकानंदः एकः महापुरुषः। स्वामी विवेकानंद एक महापुरुष थे। तस्य चरितं सर्वदा स्मरणीयं भवति। उनका चरित्र हमेशा स्मरणीय होता है। विवेकानंदस्य जन्म कलकत्ता नगरे अभवत्। विवेकानंद का जन्म कलकत्ता नगर में हुआ। तस्य पिता विश्वनाथ दत्तः। उनके पिता विश्वनाथ दत्त थे। तस्य माता च भुवनेश्वरी देवी और उनकी माता भुवनेश्वरी देवी थी। तस्य प्रथमं नाम नरेंद्रः इति आसीत्। उनका पहला नाम नरेंद्र था। नरेंद्रः बाल्यात् एव क्रीडापटुः, दयालुः, विचारशीलः च आसीत्। नरेंद्र बचपन से ही खेल में चतुर, दयालु और विचारशील थे। ईश्वरस्य अस्तित्व विषये तस्य शंका आसीत्। ईश्वर के अस्तित्व के विषय में उनको शंका थी। शास्त्राणाम् अध्ययनेन अपि तस्य शंका परिहारः न जातः। शास्त्रों के अध्ययन से भी उनकी शंका का समाधान नहीं हुआ। बहूनां पंडितानां साधूनां च सकाशात् अपि शंका परिहारः न अभवत्। बहुत पंडितों और साधुओं के संपर्क से भी शंका का समाधान नहीं हुआ। अन्ते श्रीरामकृष्ण परमहंसस्य सकाशात् तस्य संदेह परिहारः अभवत्। अंत में श्रीरामकृष्ण परमहंस के संपर्क से उनका शंका का समाधान हुआ। श्रीरामकृष्णस्य दिव्य प्रभावेन नरेंद्रः आकृष्टः अभवत्। श्रीरामकृष्ण के दिव्य प्रभाव से नरेंद्र आकृष्ट हुआ। संन्यासम अंगीकृत्य तस्य शिष्यः अभवत्। संन्यास धारण करके उनके शिष्य हुए। सर्वत्र रामकृष्णस्य उपदेशानां प्रचारं कर्तुं प्रस्थितवान्। सभी जगह श्री रामकृष्ण के उपदेशों का प्रचार करने के लिए चल पड़े।
सः विश्वधर्मसम्मेलने भागं ग्रहीतुम् अमेरिकादेशस्य शिकागो नगरं गतवान्। वे विश्वधर्मसम्मेलन में हिस्सा लेने के लिए अमेरिका देश के शिकागो नगर गए। तत्र विविधदेशीयान् जनान् उद्दिश्य हिन्दूधर्मविषये भाषणं कृतवान्। वहाँ अनेक देशों के लोगों के उद्देश्य से हिंदू धर्म विषय पर भाषण किए। तेन सह विश्व प्रसिद्धः अभवत्। उससे वे विश्व प्रसिद्ध हुए। तदनन्तरं सः देश विदेशेषु भारतीय दर्शनस्य हिंदू धर्मस्य च प्रचारं कृतवान्। उसके पश्चात वे देश विदेशों में भारतीय दर्शन का और हिंदू धर्म का प्रचार किए। केचन विदेशीयाः अपि तस्य शिष्याः अभवन्। कई विदेशी भी उनके शिष्य हुए। भारते अन्यत्र च रामकृष्णमठान् संस्थापितवान्। भारत में अन्यत्र भी रामकृष्ण मठों का स्थापना किए। एते मठाः अधुना अपि भारतीय दर्शनस्य प्रचारकार्यं निर्वहन्ति। ये मठ आज भी भारतीय दर्शन के प्रचार कार्य का निर्वहन करते हैं। विवेकानंदस्य वाणी चैतन्यदायिनी आसीत्। विवेकानंद की वाणी चैतन्यदायिनी थी। सः भारतीयान् उत्तिष्ठत् जाग्रत् दीन देवो भव दरिद्र देवो भव इति संबोधितवान्। वे भारतीयों को उठो, जागो, दीन देवता के समान होए, दरिद्र देवता के समान होवे, ऐसा संबोधित किए। तस्य उपदेशाः अमूल्याः। उनके उपदेश अमूल्य थे। विवेकानंदः जीवनस्य 39तमे अल्पे एव वयसि समाधिं गतवान्। विवेकानंद जीवन के 39वें वर्ष में कम आयु में ही समाधि को चले गए। धन्यः सः महापुरुषः। धन्य है वे महापुरुष। भैया बहन, अब इस पाठ के अंत में कुछ अभ्यास कार्य के अंतर्गत प्रश्न दिए गए हैं। आइए उनके बारे में जानते हैं। अभ्यासाः। प्रथमः प्रश्नः। एतेषां प्रश्नानाम् उत्तराणि लिखतु। इन प्रश्नों के उत्तर लिखिए। क. विवेकानंदस्य जन्म कुत्र अभवत्? विवेकानंदस्य जन्म कलकत्ता नगरे अभवत्। ख. विवेकानंदस्य पिता कः? विवेकानंदस्य पिता विश्वनाथ दत्तः। ग. विवेकानंदस्य माता का? विवेकानंदस्य माता भुवनेश्वरी देवी। घ. विवेकानंदस्य प्रथमं नाम किम आसीत्? विवेकानंदस्य प्रथमं नाम नरेन्द्रः आसीत्। अंग. कस्य अस्तित्वविषये नरेन्द्रस्य शंका आसीत्? ईश्वरस्य अस्तित्वविषये नरेन्द्रस्य शंका आसीत्। च. कस्य सकाशात् नरेन्द्रस्य संदेहपरिहारः अभवत्? रामकृष्ण परमहंसस्य सकाशात् नरेन्द्रस्य संदेहपरिहारः अभवत्। छ. विवेकानन्दः अमेरिकादेशं किमर्थं गतवान्? विवेकानन्दः अमेरिकादेशं
विश्वधर्मसम्मेलने भागं ग्रहीतुं गतवान्। ज सः देशविदेशेषु कस्य प्रचारं कृतवान्? सः देशविदेशेषु भारतीयदर्शनस्य हिन्दूधर्मस्य च प्रचारं कृतवान्। झ विवेकानन्दस्य वाणी कीदृशी आसीत्? विवेकानन्दस्य वाणी चैतन्यदायिनी आसीत्। य विवेकानन्दः भारतीयान् किम् इति सम्बोधितवान्? विवेकानन्दः भारतीयान् उत्तिष्ठत्, जाग्रत्, दीनदेवो भव, दरिद्रदेवो भव इति सम्बोधितवान्। द्वितीयः प्रश्नः। रिक्तस्थाने उचितं पदं लिखतु। रिक्त स्थान में उचित पद लिखिए। क स्वामी विवेकानन्दः एकः रिक्तस्थानम्। स्वामी विवेकानन्दः एकः महापुरुषः। ख तस्य चरितं सर्वदा रिक्तस्थानं भवति। तस्य चरितं सर्वदा स्मरणीयं भवति। ग विवेकानन्दः बाल्ये रिक्तस्थानं च आसीत्। विवेकानन्दः बाल्ये क्रीडापटुः, दयालुः, विचारशीलः च आसीत्। घ रिक्तस्थानम् अध्ययनेन अपि तस्य शङ्कापरिहारः न अभवत्। शास्त्राणाम् अध्ययनेन अपि तस्य शङ्कापरिहारः न अभवत्। अंग श्रीरामकृष्णस्य रिक्तस्थानं नरेन्द्रः आकृष्टः अभवत्। श्रीरामकृष्णस्य दिव्यप्रभावेन नरेन्द्रः आकृष्टः अभवत्। च रामकृष्णमठाः अधुना अपि रिक्तस्थानं च प्रचारकार्यं निर्वहन्ति। रामकृष्णमठाः अधुना अपि भारतीयदर्शनस्य हिन्दूधर्मस्य च प्रचारकार्यं निर्वहन्ति। तृतीयः प्रश्नः। एतेषां पदानाम् उपयोगेन वाक्यानि रचयतु। इन पदों के उपयोग से वाक्य बनाइए। सर्वदा सः सर्वदा पाठं स्मरति। तस्य नाम राकेशः। क्रीडापटुः विवेकानन्दः क्रीडापटुः आसीत्। शङ्का सः शङ्का करोति। शिष्यः राजीवः मम शिष्यः अस्ति। आसीत् सुदामा निर्धनः आसीत्। अन्यत्र छात्रः अन्यत्र गच्छति। वाणी तस्य वाणी रसवती अस्ति। भाषणं शोभनम् अस्ति। प्रसिद्धः भारते तीर्थराजः प्रयागः प्रसिद्धः अस्ति। चतुर्थः प्रश्नः। क स्वामी विवेकानन्दस्य बाल्यविषये लिखतु। स्वामी विवेकानन्दः एकः महापुरुषः। सः एकः प्रतिभावान् बालकः आसीत्। सः दयालुः आसीत्। सः क्रीडापटुः आसीत्। सः विचारशीलः आसीत्। ईश्वरस्य विषये तस्य शङ्का आसीत्। ख स्वामी विवेकानन्दस्य उपदेशान् लिखतु। स्वामी विवेकानंद के उपदेशों को लिखिए। स्वामी विवेकानन्दस्य उपदेशाः अमूल्याः। सः उपदिशति। उत्तिष्ठत्, जाग्रत्, दीनदेवो भव, दरिद्रदेवो भव इति। पंचमः प्रश्नः। एतानि पर्यायपदानि लिखतु। इनके पर्याय पद लिखिए।
बाल्यम शैशवम साधुः सज्जनः दरिद्रः निर्धनः क्रीडा खेलनम शंका संदेहः पिता जनकः माता जननी शिष्याः छात्राः इति एवं असत्यम मिथ्या। षष्ठः प्रश्नः एतानि विपरीतार्थक पदानि पठतु च लिखतु। इनके विपरीतार्थक पद पढ़िए और लिखिए। दरिद्रः धनिकः साधुः दुष्टः संशयः निश्चयः आसीत् नासीत् अल्पायुः दीर्घायुः सर्वत्र एकत्र अंगीकृत्य निराकृत्य उत्तिष्ठतु उपविशतु सदय निर्दय स्वाधीनः पराधीनः। सप्तमः प्रश्नः अन्य महापुरुषाणां चरितानि लिखतु। अन्य महापुरुषों के चरित्र को लिखिए। शिवाजी एकः महान राजा आसीत्। तस्य जन्म शिवनेरी दुर्गे अभवत्। तस्य पिता शाहजी आसीत्। तस्याः माता जीजाबाई आसीत्। जीजाबाई धर्मपरायणा नारी आसीत्। शिवराजस्य गुरु कोण्डदेव आसीत्। सः मुगल साम्राज्यस्य विरोधः कृतवान्। शिवराजस्य वीरगाथा भारते प्रसिद्धः। धन्यः सः महापुरुषः। भैया बहन, इस प्रकार से आज की यह प्रस्तुति संपन्न होती है। यदि आपको यह प्रस्तुति अच्छी लगी हो तो इस वीडियो को लाइक करें, अपने मित्रों के बीच अधिक से अधिक शेयर करें और चैनल को सब्सक्राइब करें। आगे फिर नए वीडियो के साथ मैं उपस्थित होऊंगा। तब तक के लिए धन्यवाद। नमो नमः। पुनर्मिलामः।